श्रीमद् भागवतम् इरण्डावद् स्कन्धं 10வது अध्यायम्। अथ दशमोऽध्यायः। श्रीशुक उवाच। अत्र सर्गो विसर्गश्च स्थानं पोषणमूर्तयः मन्वन्तरेषानुकथा निरोधा मुक्तिराश्रयः। दशमस्य विशुद्ध्यर्थं नवानामिह लक्षणं वर्णयन्ति महात्मानः श्रुतनार्देन चाञ्जसा। भूतमात्रेन्द्रियधियां जन्मसर्गवुदाहृतः ब्रह्मणो गुणवैषम्याद् विसर्गपौरुषस्मृतः। स्थितिर्वैकुण्ठविजय पोषणं तदनुग्रहः मन्वन्तराणि सद्धर्म ऊतयः कर्मवासनाः। अवतारानुचरितं हरेश्चास्यानुवर्तिनां सदामीशकथा प्रोक्ता नानाख्यानोपबृंहिताः। निरोधोऽस्यानुशयनमात्मनः सहशक्तिभिः मुक्तिर्हित्वान्यथा रूपं स्वरूपेण व्यवस्थितिः। आभासश्च निरोधश्च यतश्चाध्यवसीयते स आश्रयः परं ब्रह्म परमात्मेति शब्द्यते। योऽध्यात्मिकोऽयं पुरुषः सोऽसावेवादिदैविकः यस्तद्रोभयविच्छेदः पुरुषो हि आदिभौतिकः। एकमेकतराभावे यथा नोपलभामहे त्रितयं तत्रयो वेदस आत्मा स्वाश्रयाश्रयः। पुरुषोऽण्डं विनिर्भिद्य यदासौ स विनिर्गतः आत्मनो यनमन्विच्छन्नपोष्ट्राक्षिशुचिः तास्ववात्सीत् स्वसृष्टासु सहस्रपरिवत्सरान् तेन नारायणो नाम यदापपुरुषोद्भवः। द्रव्यं कर्म च कालश्च स्वभावो जीव एव च यदनुग्रहतः सन्ति न सन्ति यदुपेक्षया। एको नानात्वमन्विच्छन् योगतल्पात् समुत्थितः वीर्यं हिरण्मयं देवो मायया व्यसृजत्रिधा। अधिदैवम् अथाध्यात्मम् अधिभूतमिति प्रभुः यथैकं पौरुषं वीर्यं त्रिधा भिद्यत तच्छृणु। अन्तःशरीर आकाशात् पुरुषस्य विचेष्टतः ओजस्सहो बलं जज्ञे ततः प्राणो महानसुः। अनुप्राणन्ति यं प्राणाः प्राणन्तं सर्वजन्तुषु अपानन्तम् अपानन्ति नरदेवम् इवानुगाः। प्राणेन क्षिपता क्षुद्रतृढान्तरा जायते प्रभोः पिपासतो जक्षतश्च प्राङ्मुखं निरभिद्यत। मुखतस्तालु निर्भिन्नं जिह्वा तत्रोपजायते ततो नानारसो जज्ञे जिह्वया योऽधिगम्यते। विवक्षोर्मुखतो भूम्नो वाग्निर्वाग्व्याहृतं तयोः जले वै तस्य सुचिरं निरोधः समजायत। नासिके निरभिद्येतां दोधूयति न बश्वति तत्र वायुर्गन्धवहो घ्राणो नसि जिगृक्षतः। यदा आत्मनि निरालोकम् आत्मानं च दिक्तृक्षतः
निर्भिन्ने ह्यक्षिणितस्य ज्योतिषाक्षुद्गुणग्रहः बोध्यमानस्य ऋषिभिरात्मनस्तज्जिकृक्षतः कर्णौ च निरभिद्येतां दिशश्रोत्रं गुणग्रहः वस्तुनो मृदुकाठिन्य लघुगुर्वोष्णशीततां जिगृक्षतस्त्वं निर्भिन्ना तस्यां रोममहीरुहाः तत्र चान्दर्बहिर्वातस्त्वचालब्धगुणो वृतः हस्तोरुरुहतुस्तस्य नानाकर्मचिकीर्षया तयोस्तु बलमिन्द्रश्च आधानम् उभाश्रयम् गतिं जगिष्यतपादौ रुरुहातेऽभिकामिकां पद्भ्यां यज्ञस्वयं हव्यं कर्मभिः क्रियते नृभिः निरभिद्यत शिष्णो वै प्रजानन्दामृतार्तिनः उपस्थ आसीत् कामानां प्रियं तदुभयाश्रयम् उत्सिसृक्षोर्धातुमलं निरभिद्यत वैगुदम् ततः पायुस्ततो मित्र उत्सर्ग उभयाश्रयः आसीस्पृशो पुरःपुर्यानाभिद्वारम् अपानतः तत्रापानस्ततो मृत्यो पृथक्त्वम् उभाश्रयम् आदित्सोरन्नपानानाम् आसन् कुक्ष्यन्त्रनाडयः नद्यसमुद्राक्षतयोस्तुष्टिपुष्टिस्तथाश्रये निदित्यासोरात्ममायां हृदयं निरभिद्यत ततो मनस्ततः चन्द्र सङ्कल्पकाम एव च त्वक्चर्म मांसरुधिरामेधोर्मज्जास्ति धातवः भूम्यप्तेजो मया सप्त प्राणो व्योमां भुवायुभिः गुणात्मकानीन्द्रियाणि भूतादिप्रभागुणाः मनः सर्वविकारात्मा बुद्धिर्विज्ञानरूपिणी एतद्भगवतो रूपं स्थूलं देव्या हृतं मया मह्यादिभिः शावरणैरष्टभिर्बहिरावृतम् अतः परं सूक्ष्मतमम् अव्यक्तं निर्विशेषणम् अनादिमध्यनिधनं नित्यं वाङ्मनसः परम् अमुनि भगवद्रूपे मया ते अनुवर्णिते उभे अपि न गृह्णन्ति माया सृष्टे विपश्चितः स वाच्यवाचकतया भगवान् ब्रह्मरूपदृक् नामरूपक्रिया दत्ते स कर्मा कर्मकः परः प्रजापतिन्मनो देवान् ऋषीन् पितृगणान् पृथक् सिद्धचारण गन्धर्वान् विद्यात्रासुरगुह्यकान् किन्नरा अप्सरसो नागान् सर्पान् किं पुरुषोरगान् मातृरक्ष पिशाचांश प्रेतभूतविनायकान् कूष्माण्डोन्मादवेतालान् यातुधानान् ग्रहानपि खगान् मृगान् पशून् वृक्षान् गिरीन् नृपसरीसृपान् द्विविधा चतुर्विधा येन्ये जलस्थलनभोकसः कुशला कुशला मिश्रा कर्मणां गदयस्त्विमाः सत्वं रजस्तम इति तिस्रः सुरनृनारकाः तत्राप्येकैकशो राजन् भिद्यन्ते गतयस्त्रिधा यदैकैकतुरो अन्याभ्यां स्वभाव उपहन्यते
स एवेदं जगद्धाता भगवान् धर्मरूपधृक् पुष्णाति स्थापयन् विश्वं त्रियं नरसुरात्मभिः ततः कालाग्निरुद्रात्मा यत्सृष्टमिदमात्मनः संनियच्छति कालेन गणानीकमिवानिलः इत्थं भावेन कथितो भगवान् भगवत्तमः नेतं भावेन हि परं द्रष्टुमर्हन्ति सूरयः नास्य कर्मणि जन्मादौ परस्यानुविधीयते कर्तृत्वप्रतिषेधार्थं मायया आरोपितं हि ततो अयं तु ब्रह्मणः कल्पः सविकल्पवुदाहृतः विधिसाधारणो यत्र सर्गा प्राकृतवैकृताः परिमाणं च कालस्य कल्पलक्षणविग्रहम् यथा पुरस्ताद् व्याख्यास्ये पाद्मं कल्पमथो शृणु शौनक उवाच यथाहनो भवान् सूत क्षत्था भागवतोत्तमः चचार तीर्थानि भुवस्त्यक्त्वा बन्धून् सुदुस्त्यजान् कुत्र कौशारवेस्तस्य संवादोऽध्यात्मसंश्रितः यद्वास भगवांस्तस्मै पृष्टस्तत्त्वमुवाचः ब्रूहीणस्तदिदं सौम्य विदुरस्य विचेष्टितं बन्धुध्यागनिमित्तं च तथैवागतवान् पुनः सूत उवाच राज्ञा परीक्षितः पृष्टो यदवोचन् महामुनिः तद्वोभिदास्ये शृणुत राज्ञप्रश्नानुसारतः इति श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादश साहस्र्यां पारमहंस्यां संहितायां द्वितीयस्कन्धे पुरुषसंस्थानुवर्णनं नाम दशमोऽध्यायः इति द्वितीयस्कन्धः समाप्तः। हरिः ओम् तत्सत्। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।